नारायणीयं दशकं 1 श्लोकं 6 तत्ते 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 प्रत्यग्रधाराधर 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 ललितकलाय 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 अवली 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 ललितकलाय अवली become ललितकलायावली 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 केलिकारं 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 तत्ते प्रत्यग्रधाराधर तत्ते प्रत्यग्रधाराधर तत्ते प्रत्यग्रधाराधर ललितकलायावली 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 केलिकारं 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 तत्ते प्रत्यग्रधाराधर तत्ते प्रत्यग्रधाराधर तत्ते प्रत्यग्रधाराधर ललितकलायावली केलिकारं ललितकलायावली केलिकारं ललितकलायावली केलिकारं. Now the first line together. तत्ते ते प्रत्यग्रधाराधर ललितकलायावली केलिकारं तत्ते प्रत्यग्रधाराधर ललितकलायावली केलिकारं तत्ते प्रत्यग्रधाराधर ललितकलायावली केलिकारं. Now the second line. लावणस्य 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 ऐकसारम् ऐकसारम् ऐकसारं. When these two join, लावण्यस्यैकसारं लावण्यस्यैकसारं. सकृति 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 जन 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 दृशां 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 सकृति जनदृशां सकृति जनदृशां सकृति जनदृशां. पूर्ण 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 पुण्य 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 अवतारम् अवतारम् अवतारं. पुण्य अवतारं become पुण्यावतारं पुण्यावतारं पुण्यावतारं. सकृति जनदृशां सकृति जनदृशां सकृति जनदृशां पूर्णपुण्यावतारं पूर्णपुण्यावतारं पूर्णपुण्यावतारं. लावण्यस्यैकसारं लावण्यस्यैकसारं लावण्यस्यैकसारं. सकृति जनदृशां सकृति जनदृशां सकृति जनदृशां पूर्णपुण्यावतारं पूर्णपुण्यावतारं पूर्णपुण्यावतारं. Now the second line together. लावण्यस्यैकसारं सकृति जनदृशां पूर्णपुण्यावतारं लावण्यस्यैकसारं सकृति जनदृशां पूर्णपुण्यावतारं लावण्यस्यैकसारं सकृति जनदृशां पूर्णपुण्यावतारं. Now third line. लक्ष्मी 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 निःशङ्क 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 लीला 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 निलयनं निलयनं निलयनं. लक्ष्मी निःशङ्क लक्ष्मी निःशङ्क लक्ष्मी निःशङ्क लीला निलयनं लीला निलयनं लीला निलयनं. अमृत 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 स्यन्द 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 सन्दोहं सन्दोहं सन्दोहम् अन्तः अन्तः अन्तः. अमृतस्य सन्दोहमन्तः सन्दोहम् and अन्तः become सन्दोहमन्तः. अमृतस्यन्द सन्दोहमन्तः अमृतस्यन्द सन्दोहमन्तः अमृतस्यन्द सन्दोहमन्तः. लक्ष्मी निःशङ्कलीला लक्ष्मी निःशङ्कलीला लक्ष्मी निःशङ्कलीला निलयनममृतस्यन्द सन्दोहमन्तः
निलयनममृतस्य सन्दोहमन्तः निलयनममृतस्य सन्दोहमन्तः लक्ष्मीनिःशङ्कलीला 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 निलयनममृतस्य सन्दोहमन्तः निलयनममृतस्य सन्दोहमन्तः निलयनममृतस्य सन्दोहमन्तः लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः. Now the fourth line. सिञ्चत् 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 सञ्चिन्तकानां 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 सिञ्चत् सञ्चिन्तकानां सिञ्चत् सञ्चिन्तकानां सिञ्चत् सञ्चिन्तकानां वपुः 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 अनुकलये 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 वपुः अनुकलये बिकम् वपुरनुकलये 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 सिञ्चत् सञ्चिन्तकानां सिञ्चत् सञ्चिन्तकानां सिञ्चत् सञ्चिन्तकानां वपुरनुकलये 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 मारुतागारनाथ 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 सिञ्चत् सञ्चिन्तकानां सिञ्चत् सञ्चिन्तकानां सिञ्चत् सञ्चिन्तकानां वपुरनुकलये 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 मारुतागारनाथ मारुतागारनाथ मारुतागारनाथ. Now the fourth line together. सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ. Now let's repeat the third and fourth line separately. लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ. Now the third and fourth line together. लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ. Now let's repeat the first and two together, third and fourth together, then the whole shloka together. तक्ते प्रत्यग्रधाराधर ललितकलायावली केलिकारं तक्ते प्रत्यग्रधाराधर ललितकलायावली केलिकारं तक्ते प्रत्यग्रधाराधर ललितकलायावली केलिकारं लावण्यस्यैकसारं सकृतिजनदृशां पूर्णपुण्यावतारं लावण्यस्यैकसारं सकृतिजनदृशां पूर्णपुण्यावतारं लावण्यस्यैकसारं सकृतिजनदृशां पूर्णपुण्यावतारं तत्ते प्रत्यग्रधाराधर ललितकलायावली केलिकारं लावण्यस्यैकसारं सकृतिजनदृशां पूर्णपुण्यावतारं तत्ते प्रत्यग्रधाराधर ललितकलायावली केलिकारं
लावण्यसैकसारं सकृतिजनदृशां पूर्णपुण्यावतारं तक्ते प्रत्यग्रधाराधर ललितकलायावलीकेलिकारं लावण्यस्यैकसारं सकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ तक्ते प्रत्यग्रधाराधर ललितकलायावलीकेलिकारं लावण्यसैकसारं प्रकृतिजनदृशां पूर्णपुण्यावतारं लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ तक्ते प्रत्यग्रधाराधर ललितकलायावलीकेलिकारं लावण्यस्यैकसारं सकृतिजनदृशां पूर्णपुण्यावतारं लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ तक्ते प्रत्यग्रधाराधर ललितकलायावलीकेलिकारं लावण्यस्यैकसारं कृतिजनदृशां पूर्णपुण्यावतारं लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ तक्ते प्रत्यग्रधाराधर ललितकलायावलीकेलिकारं लावण्यस्यैकसारं सकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ तत्ते प्रत्यग्रधाराधर ललितकलायावलीकेलिकारं लावण्यस्यैकसारं सकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्कलीला निलयनममृतस्य सन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ